ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। नारायणीयं दशकं 4 श्लोका 14। तस्य च क्षितिपयो महः अनिल महोनिल तस्य च क्षितिपयो महोनिल तस्य च क्षितिपयो महोनिल तस्य च क्षितिपयो महोनिल द्यो महत् प्रकृति सप्तक आवृत्तिः द्यो महत् प्रकृति सप्तकावृत्तिः तस्य च क्षितिपयो महोनिल द्यो महत् प्रकृति सप्तकावृत्तिः तस्य च क्षितिपयो महोनिल द्यो महत् प्रकृति सप्तकावृत्तिः तस्य च क्षितिपयो महोनिल द्यो महत् प्रकृति सप्तकावृत्तिः तत् तत् आत्मकथया तक्तदात्मकतया विशन् सुखी तक्तदात्मकतया विशन् सुखी याति ते पदम् अनावृतं विभो याति ते पदमनावृतं विभो तक्तदात्मकतया विशन् सुखी याति ते पदमनावृतं विभो तक्तदात्मकतया विशन् सुखी याति ते पदमनावृतं विभो तक्तदात्मकतया विशन् सुखी याति ते पदमनावृतं विभो तस्य च क्षितिपयो महोनिल द्यो महत् प्रकृति सप्तकावृत्तिः तक्तदात्मकतया विशन् सुखी याति ते पदमनावृतं विभो तस्य च क्षितिपयो महोनिल द्यो महत् प्रकृति सप्तकावृत्तिः तक्तदात्मकतया विशन् सुखी याति ते पदमनावृतं विभो तस्य च क्षितिपयो महोनिल द्यो महत् प्रकृति सप्तकावृत्तिः तक्तदात्मकतया विशन् सुखी याति ते पदमनावृतं विभो तस्य च क्षितिपयो महोनिल द्यो महत् प्रकृति सप्तकावृत्तिः तक्तदात्मकतया विशन् सुखी याति ते पदमनावृतं विभो तस्य च क्षितिपयो महोनिल द्यो महत् प्रकृति सप्तकावृत्तिः तक्तदात्मकतया विशन् सुखी याति ते पदमनावृतं विभो तस्य च क्षितिपयो महोनिल द्यो महत् प्रकृति सप्तकावृत्तिः तक्तदात्मकतया विशन् सुखी याति ते पदमनावृतं विभो।